मनस्वन्ता सत्पतिर्मामहे मेघावाचे जुष्टो असूरो मघोनाः श्रीविष्णोऽग्ने दशभिः सहस्रैर्वैश्वानरत्यरुणश्चिकेत यो मे सता च विंशतिम् च गोनाम् हरीकयुक्ता सुधुरा ददाति वैश्वानरसृष्टोतो वावृधानो यच्छत्यरुणाय शर्म देवाते अग्ने सुमतिम् च कानो न विष्ठाय नवमन्त्रसदस्योः यो मे गिरस्तु विजातस्य पूर्वीर्युक्तेनाभित्यरुणो गृह्णाति यो मयिति प्रवोचत्यश्वमेधाय सूरजे दददृजासनिञ्जते सजन् मेधामृतायते यस्य मा परुषा सदमुद्धर्षयन् चुक्षणाः अश्वमेधस्य दाराः सोमाजिवत्याशिरः इन्द्राग्नि सददान्यश्वमेधे सुवीर्यम् क्षत्रम् धारयतम् बृहद्दिवि सूर्याणि वाजनम् समिद्धो अग्निर्दिवि ज्योतिरश्रेत् प्रत्यङ्गुरुसमुर्विजानि भाति ये दिप्राजी विश्ववारानमोऽभिर्देवा ईलाना हविषा घृताजी समिध्यमानो अमृतस्य राजसि हविष्कृण्वन्तम् सरसे स्वस्मये विश्वम् सधत्ते द्रवीणम् यमिन्वस्याधिध्यमग्ने च धत्तयित्पुरः अग्ने सद्धमहते सौभगाय तवद्युम्नान्युत्तमानि सन्तु सञ्जास्पत्यम् सुयममागृष्टशत्रुजतामभितिष्ठामहांसि समिद्धस्य प्रमहसोऽग्ने वन्दे तपश्रियम् ऋषभोद्युम्नवाङ्गसि समध्वरेष्विध्यसे समिद्धो अग्नाहुरदेवान्यक्षिस्वध्वर त्वम् हि हव्यमानसि आजुहोतादुभस्य राज्ञिम् प्रायत्यध्वरे वृणीध्वम् हव्यवाहनम् त्रर्यमामनुषो देवता दाद्रीरोचनादिव्याधारयन्त अर्चन्ति मरुतः पूतदक्षास्त्वमेषामृषीरिन्द्रासि धीराः अनुयदीम् मरुतो मन्दसानमार्चन्निन्द्रम् पविवांसम् सुतस्य आदत्तवज्रमभियदहिंहन्नपो जह्वीरसृजत्सत्तबाहु उत ब्रह्माणो मरुतो मे अस्येन्द्रस्तोमस्य सुषूरस्य पेयाः तदधिहव्यम् मनुषेका अविन्ददहन्नहिम् पपिपाङ्गिन्द्रो अस्य आद्रोदसीवितरम् विष्कभागत्संविव्यानश्चिद्धियसे मृगङ्काः जिगत्तिमिन्द्रो अपजद्गूरानः प्रतिश्वसम् तपपदानवम् हन् अध कृत्वा मघवन्तुभ्यम् देवा अनुविश्वे अदतु सोमवेयम् यः सूर्यस्य हरितः पदम् जीः पुरस्वतीरुपराजेत शेखः न भजदस्य न पतिम् च भोगान् साकम् वज्रेण मघवाः विगृह्यते अर्चन्तीन्द्रम् मरुतस्वधस्थेत्रैष्टुभेन वचसा बाधरत्या सखा सख्ये अवदत्तूयमग्निरस्य कृत्वा महिषात्री सदानि दीशाकमिन्द्रो मनुषस्सरांसि सुतम् प्रीभद्रत्रहत्याय सोमम् श्रीयच्छतामहिषा नाम घोमास्त्रीसरांसि मघवाः सोम्यापाः कार्म्यविश्वे अस्मन्तदेवाभरमिन्द्राय यदहिम् जघान ईरजातम् गृहमिन्द्रयूजुवानेभिरस्मैः अन्वानो अत्र सरथम् ययाथकुत्सेन देवैरवनोर्घसुर्णम् प्राण्यच्चक्रवा बृहः सूर्यस्य कुत्सायान्यद्वरीभो जातवेकः अनासोदस्योम् रमणोपधेरनिदुर्जोनावृणम् वृद्धवाचः स्तोमासस्पारोदीपीतेरवर्धन्नरम् धयो वैचधिनादभिप्रुम्
आत्वा विजिस्वा सख्याजचक्रे पदम् भक्तिरपि वत्सोमस्य नवग्मासः सुतसो मास इन्द्रम् दशग्मासो अभ्यर्थ्यम् त्यक्कैः द्रव्यम् त्रिदूर्वमभिधानवन्तम् तम् चिन्नरस्य समाना अपौरन् ततो देवरीचराणि विद्वान् वीर्यामखपञ्चा जगत्थ दासोऽनुनव्या गणवस्तविष्ठप्रेदुताते विदते शुभ्रवाम एता विश्वाचकृताम् इन्द्रभोजवरीतो जरुषा वीर्येण या चिन्ववज्रम् गणवोदृष्ट्वान्नते भक्तादविष्ट्या अस्ति तस्याः इन्द्रब्रह्म क्रियमाणाजुषस्वजाते सविष्टनम् या अकर्म अस्त्रेव भद्रा सुकृता वसूयूरधन्नधीरस्वपा अदक्षम् वा अस्य वीरको अवश्यनिन्द्रम् सुकरधमीयमानम् हरिभ्याम् यो राजा भद्रीसुतसोमवीक्षन्ततो गोगन्ता पुरुहूतभूति अवादक्षम् परमस्य सस्वरुग्रमीधातुर्वाजमिच्छन् अपृच्छमन्याम् उददेमाहुरिन्द्रनरो बुबुधानासेव प्रणवयम् सुते याते कृतानीन्द्रप्रभाभजानि नो विदोषः वेदविद्वान् क्षणवच्च विद्वान् महदेशम् मखवा सर्वसेनः स्थिरम् मनश्च कृषे जातयिन्द्रपेषीदेको युधरे भूजसश्चित् अस्मानम् चिच्छवसादिद्युतो वीतो गवामूर्वमुश्रियाणाम् परो यत्त्वम् परमाजनिष्टाः परापतिश्रुत्यम् नाम विभ्रत् अतश्चिदिन्द्रादभयम् तदेवा विश्वा अपो अजयद्दासपत्नीः तुभ्ये देदे मरुतस्तु सेवा अर्चम् जर्कम् शृण्वन्त्यन्धाः अहीमोहानमपासयानम् प्रमाजाभिर्मालिनम् सक्षदिन्द्राः विशोमृतो जलुषादानमिन्वन्नहङ्गवामघवनिम् सञ्चकानः अत्रादासस्य नमूते शिरोजदवत्तजोवनवेगातुमिच्छन् युजम् हि मामकृथा आदिनिन्द्रशिरो दासस्य नमोचेर्मछायन् अस्मानम् चित्स्वर्या अम्बर्तमानम् प्रचक्रिये वरोदसी मरुद्भ्याः स्त्रियो हि दासायूधानि चक्रे सिंहाकरन्न फला अस्य सेनाः अन्तर्ह्यख्य दुभे अस्य सेने अथो पप्रैद्युधयेतस्युमिन्द्राः समत्रगावोभितो नमन्ते हेह वत्सैर्वियूतायदासन् सन्ता इन्द्रो असृजदश्च सागैर्यदीम् सोमासस्तुषूतामन्तन् यदीम् सोमा बभृधूतामन्तन्नरो रवीदृढमस्वादनेषु पुरन्दरः प्रविवान् इन्द्रो अस्य पुनर्गवामददादुश्रियाणाम् भद्रमिदम् वृषवाग्ने अग्रङ्गवाम् चत्वारिददः सहस्रा ऋणन्तयस्य प्रजातामगानि प्रत्यग्रवीक्ष्मकृतमस्य नृणाम् सुपेद सम्मापसृजन्तस्तङ्गवाम् सहस्रैरुषमासो अग्ने तीव्र इन्द्रममन्तः सुधासोक्तो द्योष्टौ परीतज्ञायाः औच्छत्सारात्रिपरीतज्ञायाम् निरञ्जये राजनिरुसमानाम् आद्यो न वाजी रघुरज्यमानो बभ्रश्चत्वार्यसहस्रा चतुःसहस्रम् गव्यस्य मश्वः प्रत्यग्रभीष्मरुसमेष्मग्ने घर्मश्चिद्भक्तः प्रवृतेज आसीजयस्मयस्तम् वादामविप्राः इन्द्रो रथाय प्रपतम् कृणोधियमध्यस्थान् मघवामाजयन्तम् यूथेव पश्वोऽभ्यो नोति गोपारिष्टो जाति प्रथमस्विषासन् आप्रद्रवहरिगोपामिवेनः पिशङ्कराते अभिनस्वतस्व
अहित्वदिन्द्रवस्यो अन्यतस्य मेनाम् सिज्जनीवतश्च कत्थ पूज्यसहस्रः सहाजनिष्ठते तिष्ठ इन्द्र इन्द्रियाणि विश्वा राजोदयस्सुदुघा भव्रे अन्तर्विज्योतिषा संवृत्तत्तमो वः अनवस्तेरसमस्वायत क्षणकर्तावज्रम् पुरुहोदद्युमन्तम् ब्रह्माण इन्द्रम् महयन्तो अर्कैरर्धयन्नः देहम् भवावु दृष्टे यत्ते वृषणो अर्कवत्सारिन्द्रग्रावाणो अदितिः सजोषाः अनस्वासो ये परयो रथा इन्द्रेषिता अभ्यवर्तम् तलस्यूने कृते पूर्वाणि कलानानि वोचम् प्रणूतनामघवन्या जगत्थ शक्ति वो यद्विभरारोदसी उभे नवो मनभेदानुचित्ताः कलिन्दुते करणम् दस्मभिप्राहिण्यर्धन्नोदो अत्रावीमीताः शुष्णस्य विक्वरीमाया गृह्णाः प्रवित्वम् यन्नवदस्योऽङ्गसेधः त्वमवो यदवे दुर्वसाजारमयः सुदुघाः पारयिन्द्र उग्रमयातमवाहो हतुत्सम् सम्भयद्वा कुशलारन्ददेवाः इन्द्राकुत्सामहामानारथेना वामत्या अपि कर्णे वहन्तु निःश्रीमध्योधमथो निःश्रधस्तान् मघो नो हृदो भारतस्तमांसि वादस्य युक्तान् सुलिरस्थितस्वान् कविस्तिदेशो अजगन्नहस्युः विश्वे ते अत्र मरुतस्तखा जगिन्द्रब्रह्माणि च वीषीमवर्धन् सूरश्चित्रथम् परिप्रज्ञायाम् पूर्वम् नरदुपरञ्जुजुवांसम् भरच्चक्रमेतसंव्रीणाति पुरोदधत्स निष्यति कृतम् नः आयञ्जना अभिचक्षे जगामेन्द्रः सखायम् सुतसोममिच्छन् पदङ्ग्रावाभवेदिम् प्रियादेकस्य धीरमध्वर्यवस्तरन्ति ये चाकनन्त तनूते मत्ता अमृतमोते अम्भारन् भावन्धियज्ञो मृततेषु धेक्यो योजनेषु येषु ते स्याम अदद्धरुत्समसृजोऽपिकाणि त्वमन्नवान् वद्वधानाम् कर्मणाः महान्तमिन्द्रपर्वतम् वियद्वस्त्रियोऽपिधारावदानवम् त्वमुत्साम् ऋतभिर्वद्वधानाम् करम् बभूधः पर्वतस्य वज्रिन् अघञ्जिरुग्रप्रयूतम् सजानम् जघन्वाङ्गिन्द्रतवीषीमधत्ताः यस्य जन्महतो मृगस्य वधर्जगानतवीषीभिरिन्द्राः यजेकलितः प्रजन्मन्यमान आदस्मादन्यो आजनिष्ठतव्यान् चञ्चीतेषाम् स्वधयामदन्तम् विहोनपादम् सुबृधम् तमोगाम् दृढप्रभर्मादानवस्य भावम् वज्रेण वज्रीनि जघानसुष्णम् चञ्चीरस्य क्रतोभिर्निषत्तममर्मणो विददितस्य मर्म यदीन्द्रक्षत्रप्रभृतामदस्य युयुत्सन्तम् तमसि हन्येधाः चञ्चीभिच्चाकद्वयम् सयानो सूर्ये तमसि वावृधानम् तम् जन्मन्दानो वृषभस्तुतस्योच्चैरिन्द्रो अपपूज्या जघान पूज्यनिन्द्रो महतेदानवाजवधर्यमिष्टदभो अप्रतीतम् यदीम् वज्रस्य प्रभृतौ दया भविष्वस्य जन्तो रथमम् चकार यञ्जिचर्णम् मधुपम् सयानमसिन्वम् वव्रम् मह्याददुग्रः अपादमत्रम् गतावधेन निदुर्योनावृणम् वृद्धवाचम् को अस्य पुष्पम् तवीषीम् वरादले कोधना भरते अप्रदीतः इमे चेदस्य दृजसोनुदेवीन्द्रस्यौजसोभियसा जिहाते न्यास्मै देवी स्वधीतिर्दिगीत इन्द्रा जगातुरु सतीव देवे
संयतोजो युवते विश्वमाभिरनुस्वधाम्ने क्षितयो नमन्तः एकन्नत्वा सत्त्वनिम् पाञ्चजन्यम् जातम् श्रीणोमि यशसन्तनेषु तम् मे जगर्भ्र आससो न विट्टम् दोषावस्तोर्भवमानासीन्द्रम् एवायित्वा मृतुता यातयन्तम् मघाविप्रेभ्यो दतम् शृणोमि चिन्ते ब्रह्माणो गृहते सखा योजेत्वायानि ददुःकामामिन्द्र भद्रम् नो अपि वातगमनाः ॐ हरिः ॐ महीमहे तपसे दीध्येन्द्रायेत्था तपसे अतौजाने यो अस्मै सुमतिम् वाजसादौ स्तुतो जने समर्गस्थिकेत सत्त्वन्न इन्द्रभियसानो अर्कैर्हरीणाण्योग्रमश्रेः यायित्थामघवन्नजोषम् वक्षो अभिप्रार्यस्य क्षिजनान् न तेत इन्द्राभ्या अस्मदृष्ट्वा युक्तासो अब्रह्मतायतसन् तिष्ठारसमधिकम् वज्रहस्तारस्मिन् देवयमसे स्वस्वाहा गुरूयत्त इन्द्रजम् युक्तागवे जगत्थोर्परासु युध्यन् दक्षे सूर्याय चिलोकशिस्ते मृडा समत्सु दासस्य नामजिते अयम् देत इन्द्रजे च नरः स्वर्धो यज्ञानायातास्तरसाः आस्माञ्जगम्यादयिषुष्पसत्त्वाभगो नहव्यप्रभृतेषु चारुः वृक्षेण्यमिन्द्रत्वेष्योजो नृन्नानि च कृतमानो अमर्तः स नयेनीम् वसवानो रयिन्दाः प्रार्यस्तुषेतु विमघस्य दानम् एवान इन्द्रोतिभिरवपाभिगृह्णतः सूरकारून् उदत्पदम् ददतो बाजसादौ विद्वीमध्वसृषुतस्य चारोः उदत्येवापौरुकुत्सस्य सूरेस्तसदस्योभिरणिनोरराणाः परन्तु मादसस्येतासो अस्य कैरिक्षितस्य क्रतुभिर्नृतस्ते उदत्येवामारुता स्वस्य सोनाः कृत्वा मघासो विदधस्य रातौ सहस्रामेच्छवदानो ददानालोकवर्गोपूषेनार्चत् उदत्येवाध्वन्यस्य जुष्टा लक्ष्मण्यस्य सुरुजो यदानाः मन्धारायः संवरणस्य ऋषेर्व्रजम् नगावः प्रजता अविघ्मन् अजातशत्रुमजरास्पर्मत्यनुस्वधामीतादस्त्वमीयते सुनोत नवजत ब्रह्म वाहते पुरुष्कृताय प्रतनम् दधातन आयः सोमेन जठरमपि प्रदामन्ततमघवामभो अन्धसः यदि मृगाजहम् तवे महावधः सहस्रभृत्यनुसनावधम् यमते यो अस्मै धनसमुदायौधरि सोमम् सुनोति भवति द्युवाङ्गः अवापसक्रस्तदनुष्टिमोहनितनो शुभ्रम् मघवायस्कवासकः यस्यावधीप्तितरम् यस्य मातरम् यस्य शक्रो भ्रातरम् नादयीषते वेदीद्वस्य प्रजातायुधम् करो न किल्बीषादीषते वस्व आकरः न पञ्चभिर्दशभिर्वक्कारभन्नासुम् वदासजते पुष्यदाचन इरादिवेदमुजाहन्ति बाधुनिरादे भयुम् भजति गोमतिम् व्रजे वित्वक्षणस्तमृतौ चक्रमासतो विष्णुनस्वन्मतो वृधः इन्द्रो विश्वस्य जमिता विभीषणो यथा वसन्नयति दासमाज्ञाः समीम् वनेन यति भोजनम् भुषे विदासुषे फलति सूनरम् वसु दुर्गे धनध्रीयते विश्वा पुरुषनोजो अस्य तवीषीमचुक्रुधत् संयज्जनौ सुधनौ विश्वसर्धसापवेदिन्द्रो मघभागोषु सुभृषु ह्या अन्य
यमकृतप्रवे पण्युदीम् गव्यम् सृजते सत्त्वाभिर्धुनीः सहस्रतावाग्ये वेशिम् गणेशे सत्त्रीमग्नमुपमाम् केतुमर्यः तस्मापः संयतप्तीपयन्त तस्मिन् क्षत्रममापद्वेषवस्तु यस्ते साधिष्टो वस इन्द्रक्रतुष्टमाभर अस्मभ्यम् दर्शनीसहंसस्मिम् वाजेषु दुष्टरम् यदिन्द्रते चतस्रो यच्छूरसन्ति तिस्रः यद्वा पञ्चक्षितीनामभस्तत्सु नाभर आते वो वरेण्यमृषन्तमस्य हूमहे मृषादो निर्विजग्निर आहूभिरिन्द्रदुर्बणीः मृषाख्यशिराधसे जग्निरे वृष्णिदेशवाः स्वक्षत्रम् ते दृढन्मनस्तत्ताहमिन्द्रपौंस्यम् स्वन्तमिन्द्रमत्यममित्रयन्तमद्दिवः सर्वतथा च चक्रतो नियाहि सपदस्पते स्वामित्रत्रहन्तमजनासो वृत्तपरिषिरः उग्रम् पूर्णेषु पूर्ण्यम् भवन् देवाजसादये अस्माकमिन्द्रदुष्करम् पुरो यावानवादिषु स यावानन्धने धने वाजयन्तमबाहुजम् अस्माकमिन्द्रे हि नो रथमपापुरम् स्यात् अयम् साविष्टवार्यम् दिविश्रवो दधीमहि दिविस्तोमम् मनामहे स आगमनिन्द्रो लोपसूनाम् चिके दत्तातुम् दामनोरजीनाम् धर्मचरो नवम् स गस्पृशानश्च गमानः पीपतु दुग्धमंसम् आदेहनो हरिवस्सुरनिप्रेरुहत्सो मोरपर्वतस्य पृष्ठे अनुद्वाराजन्नर्वादो न हेन्द्रम् घेर्धर्मादेम पुरुहूतविश्वे चक्रण्यवृत्तम् पुरुहूतमेव देवनोऽभियामे अमतेन तद्दिवः यथा दधित्वा जनितासादावृतकुभिन्नस्तोरन्मधमन्पुरूपसूः येषग्रामेव जनितात इन्द्रेयद्दिवाचुम् बृहदाजुषाणः प्रसव्येन नखमण्डलंसि राजः प्रदक्षिणिद्धरिवो माविवेनः वृषात्वा वृषाणम् वर्धतु द्यौर्वृषाभ्याम् वहसे हरिभ्याम् स नो वृषावृषरथस्तुति प्रवृषप्रदो वृषावृन्भरेधाः यो रोहीतौ वाजिनो वाजिनीवान् निभिः सदैः सजमानापदिष्टा यो नेशमस्मै क्षिपयो नमन्ताम् सुतरशायमरुतो दुभोजा सम्भारुणा यदते सूर्यस्यादिप्वानो धृतवृष्टः स्वञ्चाः तस्मामृद्रा पुरसोऽब्जोच्छाद्य इन्द्राय सुनभामेत्याह समिद्धाग्निर्वणमस्येर्नवरिहिर्युक्तग्रावासुतसो मोजराते ग्रावानो यस्येषिरम् वदन्ति दध्रतिर्हविषापसिन्धुम् अधूर्यम् प्रतिमिच्छन्ते दिगजीपादेवहीशिराम् आस्रस्रवस्याद्रथाजघोषात् पुरुसहस्रापरिवर्तजाते न स राजाव्यतवेदस्मिन्निन्द्रश्चीव्रम् सोमम् पिबति कोशखालम् आसत्वनैरजदिहन्ति वृत्राम् क्षेदिक्षिणी सुभगो नाम पुष्यन् पुष्याक्षेमे अभियोगे भवात्युभे वृतौ सञ्जति सञ्जयाति प्रियः सूर्ये प्रियो अग्नाभवाति इन्द्राय सुतसो मोददासत् पुरोष्ट इन्द्रराधसो बिभ्रीरादिश्रतक्रतो अथानो विश्वदर्शने द्युम्ना सुक्षत्रमम् भज यदीन्द्रश्रवायमिषम् समिष्टदधिरे अप्रसेदीर्घश्रुतमम् हिरण्यवर्णदुष्टरम् सुष्मासो येते अद्दिवो मेघनाकेतसापाः उभादेवा भविष्टये दिवश्चग्मश्च राजसः उतो नो अस्य कस्य चिद्दक्षस्य तव वृत्रहन् अस्मभ्यम् ब्रह्ममाभरास्मभ्यम् रमणस्य से
नूत आभिरभिष्टिभिस्तवसर्मच्छदक्रतो इन्द्रस्यामसु गोपाः सूरस्यामसु गोपाः यदिन्द्रनिद्रमेघनास्तित्वादातमद्रिवः राधस्तन्नो विदद्वसौभजाहस्याभर यन्मन्यदेवरे जविन्द्रद्युक्षन्तराभर विद्यामदस्य देवयमगोपालस्य दामने यत्ते दित्सप्रराध्यम् मनोऽस्ति श्रुतम् बृहत् तेन दृढाचीदद्रिमहावादम् दर्शिसातले मह्यत्वम् वो मघोनाम् राजानम् चर्षणीनाम् येन्द्रमुपप्रशस्तये पूर्वेभिर्जुषे गिराः अस्मादित्काभ्यम् वच मुक्थमिन्द्राय शंस्यम् तस्मावुब्रह्मवाहसे गिरो वर्धन्त्यत्र योगिनः शुम्भन्त्यत्र यः आदाह्यद्भिः श्रुतम् सोमम् सोमपतेऽपिव वृषन्नेन्द्रविडभिर्वृत्रहन्तम वृषाग्राभामृषापदो वृषा सोमो अयम् सुतः वृषन्नेन्द्रविडभिर्वृत्रहन्तम वृषात्वा वृषणम्भुवे वज्रम् चित्राभिरूतिभिः वृषन्नेन्द्रविडभिर्वृत्रहन्तम वज्रीवृषवस्तु राषाक्षुष्णीरावृत्तासोमपावा युक्ता हरिभ्यामुपायासधर्माद्माध्यम् दिने सवने वत्सनिन्द्राः यत्त्वा सूर्यस्वद्भारस्तमसा विद्यतासुरः अक्षेत्रविद्यता मुक्तो भुवनान्यदीधयोः नो रथयदिन्द्रमाया अवो दिवो वर्तमाना अवाहन् गूढम् सूर्यम् तमसापम् प्रतेन दुरीयेण ब्रह्मणा विन्ददग्नीः मामिमम् वसन्तमत्रैरस्यादृभो वियसायानीत् त्वम् मित्रोऽसि सत्यराधास्तौ मेहावतम् वरुणश्च राजात् ग्रामो ब्रह्मायुयुजानस्य पर्यङ्कीरिणा देवान्नमसोपशिक्षन् अग्निः सूर्यस्य दिविचक्षुराधात् स्वर्भानोरुपमायाधुक्षते यम् वै सूर्यम् स्वर्भानस्तमसा विद्यतासुरः अग्रगस्तमन्वविन्दन्नज्ञा अन्ये असद्नुवन् कोर्वाम् मित्रावरुणावृतायम् दिवो वा महःपार्थिवस्य बाले ऋतस्य वासदसिद्धासीधान्नो यज्ञायते वा वसुको न वाजान् येनो मित्रो वरुणो अर्यवाजिरिन्द्ररुभुक्षा मरुतो जुषन्त नमोभिर्वाजे दधते सुव्यक्तिम् स्तोमम् रुद्राय मीढुषे सजोषाः आवाम् ज्येष्ठास्विनाहुवध्यैवादस्य पद्मन् वृक्षस्य पुष्टौ दिवो असूराय वन्मप्रान्ताम् दीवयज्ञवेभरध्वम् प्रदक्षिणो दिव्यः कण्वहोता कृतो दिवः सजोषावादो अग्निः पूषाभगप्रभृते विश्वभोजा आदिन्नजग्मुरास्वसमाः प्रवोरयम् युक्ता स्वम् भरध्वम् राजिनेषेव सेदधीतधीः सुसेवये वैरौषिजस्य होताये वयेवामरुतस्तुराणाम् प्रभो वायुम् रथयुतम् ऋणध्वम् रदेवम् विप्रम् परिकारभट्टैः शुद्धवदसामः पुरन्धेर्वस्मीर्भात्रपत्नीराधिकेतुः उपबले वन्देभिः सूर्यैः प्रयक्नीदिवश्चिरयद्भिरक्कैः उषासानक्ताः विदुषीव विश्वमाहावहदो मर्त्याय यज्ञम् अभिवो अद्ये भोष्यावदोर्रेन्वास्तोष्मलिन्द्रस्तारन्धराः धन्यासजोषाधिषणा नमोभिर्वनस्पतीम् रोषधीराजिलेषे कृतेनस्तने पर्वताः सन्तस्वैतभो एव स भोलवीराः
परिगात्योजसदा नो बद्धान् तस्मं सौन्दर्यो अभिष्टौ कृष्णोः अस्तोषि भूम्यस्य गध्वम् त्रितो न पादमपांसु वृत्ति वृणीते अग्निरेतरेण शोषैः स्वोदिष्टे शोधिरीनाधिपनाः प्रथामहे रुद्रियाय प्रभामगद्रायेति विदुषे भगाय आपोषधीरुनो बन्धुद्यौर्मनाः गिरयो वृक्षकेशाः शृणोरूढभूर्जाम् पदिर्गिरस्तनवस्तरीयाम् गिरिरः परिध्वा शृण्वन्त्वापः पुरो न शुभ्राः परिसृतो बृहानस्याग्नेः विदाजिन्नुमाहाम् तोये वदेभाप्रवाहपदस्मावाजन्तधानाः वयश्च न शुभ्वा आवयन्दिक्षुभामत्तमनूयतम् वधस्मैः आयैर्यानि पार्थिवानि जन्मा पश्चाच्छासुमकार्यवोचनम् वर्धन्ताम् गिरश्चन्द्राग्रा उदा वर्धन्तामभिरादार्णाः पदे पदे मेदिमानि धायिवरोतीवा शक्राया पायुभिश्च शिषक्कुमाता महीरसानस्मत्सोरिभिर्युगस्तर्युगणीः अथादासेव नमसा सुतानो नेवया मरुतो अच्छोक्तौ प्रश्रवतो मरुतो अच्छोक्तौ मालोहिर्बुद्ध्यो निषेधादस्माकम् भूतुपमादिवनीः इति चिन्नप्रजाली पशुपत्यैवेवासोमनदेवत्यो भादेवासोमनदेवत्यो वः अत्रा शिवाम् तन्वो धासिमस्याधराम् चिन्मे निर्विनिर्जन्यसीत ताम् वो देवास्तु मतिमूर्जयन्ती विषमस्यामवसहस्रसारोः सानस्तु तानुर्मृळयन्ती देवी प्रतिद्रवन्ती प्रियाजगम्याः अधिनैलायूथस्य मातास्मन्नदीभिरुर्वसीवारुणातु उर्वसीवाविहद्दिवारेणानाभ्योऽन्वानाम्नभृतस्यायोः शिशक्तिरवोद्यव्यस्य पुष्टेः न सन्तभावलो नन्दीधिमित्रम् भगवतीतिम् नो नमस्याः नृढज्ञानिः पञ्चहोदाशुमाप्युदोत्तमम् धावसूरोमयोभुः स्तोममती गर्जगर्भ्यात् सोनम् न माता हृद्यम् सुसेवम् ब्रह्म प्रियम् देवयीतम् जलस्त्यहम् चित्रे वरुणे जन्मायोभु कवितामङ्कवीनामुनत्तेनमभिमध्वा धृतेन तनापसो निप्रजता हितानि चन्द्राणि देवस्य विकासु पाति समिन्द्रनो मनसारे दिगोभिस्तम् सूर्यभिर्हरिभस्ताम् स्वस्ति सम्ब्रह्मणा देवयीतम् यदस्तिकम् देवानाम् सुभक्त्या यज्ञानाम् देवो भगस्य पिता राजो हंस इन्द्रो वृत्तस्य सञ्चितोदनानाम् भूतावाच भूतबापुरम् धिरवन्तु नो अमृतादस्तु रासाः फलत्वादो अप्रतीतस्य जिष्णोरजो यदप्रभ्रवामाघृतानि तदे पूर्वे भगवन्नापरासो न वीर्या अन्नोदनः कश्चनाप उपस्य यत्प्रथमम् वत्प्रदेशम् बृहस्पतिम् सवितारम् धनानाम् यः संसदे सुपदे सम्भाविष्टः पुरोवसु रागमज्जो भूमानम् प्रभोतिभिः सजमानामरिष्टा बृहस्पते भगवानः सुवीराः ये अश्वदा उतभासन्ति गोदा एव स्पदा सुभगास्ते गुरायाः विसर्मानम् कृणीवित्तमेषाम्ये भुज्यते अवृणन्तो न भुक्तैः अपव्रतान् प्रसवेवावृधानान् ब्रह्मद्विषः सूर्याद्यावयस्व यवोहते रक्षसो देववीतापचक्रेभिस्तम् मारुतो नियात यो अष्टमीम् समानस्य निन्दात् तुच्छान् कामान् करते शिष्विधानः
नमोऽस्मिजस्मिजस्मिदम् भागो विश्वस्य क्षयति भेषजश्च युष्मरामहेतौ मनसा च रुद्रम् नमो भित्तेवमसूरम् गुपस्य नमो नसो अपसोजे सुहस्ता वृक्मपत्नीर्मध्यो विद्वदत्ताः सरस्वती बृहद्दिवोकरागादशस्यन्दीर्परिवस्यन्तु शुभ्राः नसो महेशो शरणाय मेघाम् गिरम् भरेणव्यसीम् जायमानाम् जहाहनादो हितुर्वक्षणासु भूपानि नानाग्रेणोदितम् नाः नदुष्पतिस्तनयम् त्वम् ब्रुवन्तमिनस्पतिम् जनितम् नो नमस्याः यो दिवाङ्गूरदिवायद्यप्रविद्युदारोदसी उक्षमाणः येटस्तो भवानो तम् सद्धो अच्छा रुद्रस्य सूरोऽन्योऽमृतस्याः रामो राजेह वदेवा स्वस्ति वस्ति विषरस्वाजसाः नैलस्तावत्पृथिवी मङ्गलक्षणस्पतीम् प्रवृद्धि राजेवस्याः देवो देवः सुभगो भूतमह्यम् मानो माता पृथिवी दुर्मनोधात् पुरोदेवानि बाधे स्याम समस्विनो नमसा नूतनेन मयो भुवा सुप्रणीतिकमेव आनो रयम्बहतमोदवीराणा विश्वान्यमृता सौभागानि आदेन वप्रजसामूर्ण्यथा अमद्धन्ति रूपानो यन्तु मध्वा महो राजेऽपि गती सप्तमित्रो मयो भुवो जनिताजो गवीति आदृष्टतीगणासावर्तयध्यैत्याभावायाः पृथिवी अमृते इता माता मधुमता स्वहस्ता भरे भरेणो यशसामविष्टाम् आध्वर्यवश्च कृपाम् सोमधूको निप्रमाजमे भरतनादु शुक्ताम् बोधे मनः प्रथमपाह्यस्य देवमध्वो रनिमाने मदाय दशक्षिपो युज्यते बाहू अद्यम् सोमस्य जातमिताराः सुखस्ताः मध्वोदरणम् सुखमस्तिर्गिरिष्टान्तरिश्चलज्जुदुरे शुक्रवंसुः असादिते निरुषाणाय सोमत्वद्वे रक्षाय बृहते मदाय हरिरचे सुतरायोगे अन्वालिङ्गप्रजाभूषमानः मानो महीवरमतिम् सजोषणाभ्याम् देवीम् नमसा राघवपूजा अधोर्पदाय बृहतीर्विरज्ञामाग्ने भवक्षकृत्ते भजानीः अमितन्तियम् प्रथयम् भोनविप्रापपावम् ब्रह्माग्निरातवन्तः पितुम् न पुत्र उपसिप्रेषा धर्मो अग्निहृदयम् न साधि अच्छा महीर्हती सन्तमावीर्धूतो नगम् तस्मिनाः भुवध्यैः अजोहुवा सरथायातमर्वाद्गन्धम् निधिम् दुरमालिन्दनाभिम् कृतवजसो नमाभुक्तिम् दुरस्याहम् कोष्णभुतभालो न दिक्षि यावादस्तद्रविनोदामृतत्वम् आनामाभिर्भरुतो मक्षिभिस्सानारूपेभिर्दातवेदो भुवानः यज्ञम् गिरोजविदस्तुष्टतिम् च विश्वे गन्धमरुतो विश्वभूति आनो दिवो बृहतः पर्वतादा सरस्वती यजतागम् यज्ञम् अहम् देवी दुर्गाराघृताची सन्मान् नोवाचमुसती श्रीणोतु आवेशसंगीतकृष्णम् बृहन्तम् बृहस्पतिम् सदनेसादयध्वम् सावत्यो निन्दमादी दिवाम् संहिरण्यवर्णमरुणम् समेम आहन्नतिर्बृहद्दि मोरराधो विश्वेभिर्गन्तो नाभिर्गुवानः नासा नवोषधीनमृद्रस्तुधातु लिङ्गो वृषभो वायोधाः मारुष्पदेव रवे शुक्र आयोर्विमन्यवो रास्मिरासो आत्मन् सुषे
यम् नमसा रातहौ यास्युमृजन्ताय भोनभासे बृहत्प्रयो बृहते दुभ्यमग्ने धियाजुरो विधुनासस्यनन्ता देवो देवस्वभवो भूतमग्नम् मानो माता पृथिवीर्मदौधात् गो देवानि बाधे स्याम समस्तिरोरसानूतनेन मयो भुवा सुप्रणीतीकमेव आनो रयम् वाहतमोदवीराणामिष्टा